श्री गुरुभ्यो नमः हरिः ॐ श्री कृष्ण परब्रह्मणे नमः ॐ श्री कृष्ण परब्रह्मणे नमः श्रीमद्भगवद्गीता अथ द्वितीयोऽध्यायः सांख्ययोगः श्रीभगवानुवाच ययेनं वेत्ति हन्तारम् यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते ययेनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते ययेनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते ययेनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे न जायते म्रियते वा कदाचिन्नायं भूत्वा भविता वा न भूयः न जायते म्रियते वा कदाचिन्नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे न जायते म्रियते वा कदाचिन्नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे न जायते म्रियते वा कदाचिन्नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं ययेनमजमव्ययम् कथं सः पुरुषः पार्थ कथं स पुरुषः पार्थ कङ्घातयति हन्तिकम्
तं घातयति हन्तिकम्। वेदा विनाशिनं नित्यैयेन मजमव्ययम्। वेदा विनाशिनं नित्यैयेन मजमव्ययम्। कथं सः पुरुषः पार्थ खङ्घातयति हन्तिकम्। कथं सः पुरुषः पार्थ खङ्घातयति हन्तिकम्। वेदा विनाशिनं नित्यैयेन मजमव्ययम्। कथं सः पुरुषः पार्थ खङ्घातयति हन्तिकम्। वेदा विनाशिनं नित्यैयेन मजमव्ययम्। कथं सः पुरुषः पार्थ खङ्घातयति हन्तिकम्। वासांसि जीर्णानि यथा विहाय। वासांसि जीर्णानि यथा विहाय। नवानि गृह्णाति नरोपराणि। नवानि गृह्णाति नरोपराणि। तथा शरीराणि विहाय जीर्णानि। तथा शरीराणि विहाय जीर्णानि। अन्यानि संयाति नवानि देहि। अन्यानि संयाति नवानि देहि। वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि। वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि। तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहि। तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहि। वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि। तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहि। वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि। तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहि। नैनं छिन्दन्ति शस्त्राणि। नैनं छिन्दन्ति शस्त्राणि। नैनं दहति पावकः। नैनं दहति पावकः। न चैनं क्लेदयन्त्यापो। न चैनं क्लेदयन्त्यापो। न शोषयति मारुतः। न शोषयति मारुतः। नैनं छिन्दन्ति शस्त्राणि। नैनं दहति पावकः। नैनं छिन्दन्ति शस्त्राणि। नैनं दहति पावकः। न चैनं क्लेदयन्त्यापो। न शोषयति मारुतः। न चैनं क्लेदयन्त्यापो। न शोषयति मारुतः। नैनं छिन्दन्ति शस्त्राणि। नैनं दहति पावकः। न चैनं क्लेदयन्त्यापो। न शोषयति मारुतः। नैनं छिन्दन्ति शस्त्राणि। नैनं दहति पावकः। न चैनं क्लेदयन्त्यापो। न शोषयति मारुतः। हरिः ॐ तत्सत्। हरिः ॐ तत्सत्।